अथ 25 सर्गः। अवष्टब्धधनुम् रामम् क्रुद्धम् तम् रिपुघातिनम् ददर्शाश्रममागम्य खरः सह पुरःसरैः तम् दृष्ट्वा सगुणम् चापमुद्यम्य खरनिस्वनम् रामस्याभिमुखम् सूतम् चोद्यतामित्यचोदयत् स खरस्याज्ञया सूतस्तुरगान् समचोदयत् यत्र रामो महाबाहुरेको धुन्वन् धनुस्थितः तम् तु निष्पतितम् दृष्ट्वा सर्वतो रजनीचराः मुञ्चमाना महानादम् सचिवाः पर्यवारयन् स तेषाम् यातु धानानाम् मध्ये रथगतः खरः बभूव मध्ये ताराणाम् लोहिताङ्ग इवोदितः ततः शरसहस्रेण राममप्रतिमौजसम् अर्दयित्वा महानादम् ननाद समरे खरः ततस्तम् भीमधन्वानम् क्रुद्धाः सर्वे निशाचराः रामम् नानाविधैः शस्त्रैरभ्यवर्षन्त दुर्जयम् मुद्गरैरायसैः शूलैः प्रासैः खड्गैः परश्वधैः राक्षसाः समरे शूरम् निजघ्नूरोषतत्पराः ते बलाहकसङ्काशा महाकाया महाबलाः अभ्यधावन्त काकुत्स्थम् रथैर्वाजिभिरेव च गजैः पर्वतकूटाभैरामम् युद्धे जिघांसवः ते रामे शरवर्षाणि व्यसृजन् रक्षसाम् गणाः शैलेन्द्रमिव धाराभिर्वर्षमाणा महाघनाः सर्वैः परिवृतो रामो राक्षसैः क्रूरदर्शनैः तिथिष्विव महादेवो वृतः पारिषदाङ्गणैः तानि मुक्तानि शस्त्राणि यातु धानैः स राघवः प्रतिजग्राह विशिखैर्नद्योघानिव सागरः सतैः प्रहरणैर्घोरैर्भिन्नगात्रो न विव्यथे रामः प्रदीप्तैर्बहुभिर्वज्रैरिव महाचलः स विद्धः क्षतजादिग्धः सर्वगात्रेषु राघवः बभूव रामः सन्ध्याभ्रैर्दिवाकर इवावृतः विषेदुर्देव गन्धर्वाः सिद्धाश्च परमर्षयः एकम् सहस्रैर्बहुभिस्तदा दृष्ट्वा समावृतम् ततो रामस्तु सङ्क्रुद्धो मण्डलीकृतकार्मुकः ससर्ज निशितान् बाणान् शतशोथसहस्रशः दुरावारान् दुर्विषहान् कालपाशोपमान् रणे मुमोच लीलया कङ्कपत्रान् काञ्चनभूषणान् ते शराः शत्रुसैन्येषु मुक्ता रामेण लीलया आददू रक्षसाम् प्राणान् पाशाः कालकृता इव भित्त्वा राक्षसदेहांस्तांस्ते शरारुधिराप्लुताः अन्तरिक्षगता रेजुर्दीप्ताग्निसमतेजसः असङ्ख्येयास्तु रामस्य सायकाश्चापमण्डलात् विनिष्पेतुरतीवोग्रा रक्षः प्राणापहारिणः तैर्धनोंषिध्वजाग्राणि चर्माणि कवचानि च बाहून् सहस्ताभरणानूरोन् करिकरोपमान् चिच्छेद रामः समरे शतशोथसहस्रशः हयान् काञ्चन सन्नाहान् रथयुक्तान् ससारथीन् गजांश्च सगजारोहान् सहयान् सादिनस्तदा चिच्छिदुर्बिभिदुश्चैव रामबाणागुणच्युताः पदातीन् समरे हत्वा ह्यनयद्यमसादनम् ततो नालीकनाराचैस्तीक्ष्णाग्रैश्च विकर्णिभिः भीममार्तस्वरम् चक्रुश्छिद्यमाना निशाचराः तत्सैन्यम् विविधैर्बाणैरर्दितम् मर्मभेदिभिः न रामेण सुखम् लेभे शुष्कम् वनमिवाग्निना केचिद्भीमबलाः शूराः प्रासान् शूलान् परश्वदान् चिक्षिपः परमक्रुद्धा रामाय रजनीचराः तेषाम् बाणैर्महाबाहुः शस्त्राण्यावार्य वीर्यवान् जहारसमरे प्राणांश्चिच्छेद च शिरोधरान् ते छिन्नशिरसः पेतुश्छिन्न चर्मशरासनाः सुवर्णवातविक्षिप्ता जगत्याम् पादपायथा अवशिष्टाश्च ये तत्र विषण्णास्ते निशाचराः खरमेवाभ्यधावन्त शरणार्थम् शराहताः
तान् सर्वान् धनुरादाय समाश्वास्य च दूषणः अभ्यधावत्सु सङ्क्रुद्धः क्रुद्धम् क्रुद्ध इवान्तकः निवृत्तास्तु पुनः सर्वे दूषणाश्रयनिर्भयाः राममेवाभ्यधावन्त सालतालशिलायुधाः शूलमुद्गरहस्ताश्च पाशहस्ता महाबलाः सृजन्तः शरवर्षाणि शस्त्रवर्षाणि संयुगे द्रुमवर्षाणि मुञ्चन्तः शिलावर्षाणि राक्षसाः तद्बभूवाद्भुतम् युद्धम् तुमुलम् रोमहर्षणम् रामस्यास्य महाघोरम् पुनस्तेषाम् च रक्षसाम् ते समन्तादभिक्रुद्धा राघवम् पुनरार्दयन् ततः सर्वा दिशो दृष्ट्वा प्रतिशश्च समावृताः राक्षसैः सर्वतः प्राप्तैः शरवर्षाभिरावृतः सकृत्वा भैरवम् नादमस्त्रम् परमभास्वरम् समयोजयद्गान्धर्वम् राक्षसेषु महाबलः ततः शरसहस्राणि निर्ययुश्चापमण्डलात् सर्वादश दिशो बाणैरापूर्यन्त समागतैः नाददानम् शरान् घोरान् विमुञ्चन्तम् शरोत्तमान् विकर्षमाणम् पश्यन्ति राक्षसास्ते शरार्दिताः शरान्धकारमाकाशमावृणोत्स दिवाकरम् बभूवावस्थितो रामः प्रक्षिपन्निवताञ्छरान् युगपत्पतमानैश्च युगपच्च हतैर्भृशम् युगपत्पतितैश्चैव विकीर्णा वसुधाभवत् निहताः पतिताः क्षीणाश्छिन्ना भिन्ना विदारिताः तत्र तत्र स्म दृश्यन्ते राक्षसास्ते सहस्रशः सोष्णीषैरुत्तमाङ्गैश्च साङ्गदैर्बाहुभिस्तथा ऊरुभिर्बाहुभिश्चिन्नैर्नानारूपैर्विभूषणैः हयैश्च द्विपमुख्यैश्च रथैर्भिन्नैरनेकशः चामरव्यजनैश्छत्रैर्ध्वजैर्नानाविधैरपि रामेण बाणाभिहतैर्विच्छिन्नैः शूलपट्टिशैः खड्गैः खण्डीकृतैः प्रासैर्विकीर्णैश्च परश्वधैः चूर्णिताभिः शिलाभिश्च शरैश्चित्रैरनेकशः विच्छिन्नैः समरे भूमिर्विस्तीर्णाभूद्भयङ्करा तान् दृष्ट्वा निहतान् सर्वे राक्षसाः परमातुराः न तत्र चलितुम् शक्ता रामम् परपुरञ्जयम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 25 सर्गः।